नमस्कारः सुप्रभातम्। अद्यतनी वार्ताः। भुवनेश्वरं देशस्य उष्णतमं नगरम् अस्ति। सम्पूर्णे राज्ये ग्रीष्मकालीन तापः प्रचण्डः भवति। सर्वत्र अग्निवर्षा भवति। उष्णवायुना दग्धमिव शरीरम् अनुभूयते। एतादृशी सति राजधानी भुवनेश्वरे दिवसस्य अधिकतमं तापमानं 43.8 डिग्री सेल्सियस् पर्यन्तं प्राप्तम् अस्ति। तदतिरिक्तं भुवनेश्वरं राज्यस्य देशस्य च उत्तप्त नगरम् अभवत्। नवीन पट्टनायकः अद्यतः निर्वाचनं प्रचारं करिष्यति। बिजु जनता दलस्य सुप्रीमो नवीन पट्टनायकः गञ्जाम जिल्लायाः हिंजिलितः निर्वाचन प्रचारस्य प्रारम्भः करिष्यति। अस्मिन् अवसरे मुख्यमन्त्री ओडिशा नगरस्य जनानां कृते आह्वानं कृतवान् यत् अस्मिन् समये शङ्खचिह्ने सहयोगं कुर्वन्तु। मुख्यमन्त्री तथा बीजेडी सुप्रीमो नवीन पट्टनायकेन द्वयोः अभ्यर्थिनः द्विगुणं मतदानं कृत्वा विजयी कर्तुं जनान् निवेदनं कृतम् अस्ति। निर्वाचने बहुमतं प्राप्य मोइजु भारतं प्रति दृष्टि निक्षेपति। संसदीय निर्वाचने महाद्वीपस्य राष्ट्रपतेः मोहम्मद मोइजु इत्यस्य जनराष्ट्रीय कांग्रेस पक्षस्य बहुमतं प्राप्तम् अस्ति। 93 आसनेषु 68 आसनानि प्राप्य दलं सफलं कृतम् अस्ति। परन्तु अस्याः विजयस्य अनन्तरं राष्ट्रपतिः मोइजुः भारतं प्रति नेत्राणि दर्शयितुम् आरब्धवान् अस्ति। चीन देशस्य बृहत् समर्थकः इति प्रसिद्धः मोइजुः पूर्वं बहुवारं भारतविरोधी उपायान् कृतवान्, परन्तु अधुना निर्वाचनं विजित्य भारतं सङ्केतः दत्तवान्। इस्राएल सेनायाः मुख्यालये हिजबुल्ला संघस्य क्षेपणास्त्र प्रहारम्। ईरान इस्राएल देशयोः मध्ये संघर्षः वर्धमानः अस्ति। लेबनान देशे ईरान देशस्य मुख्य समर्थकेन हिजबुल संघेन इस्राएल सेना मुख्यालये क्षेपणास्त्र प्रहारः कृतः, येन द्वयोः देशयोः युद्धं वर्धते स्म। हिजबुल्ला संघः अपि क्षेपणास्त्र आक्रमणस्य उत्तरदायित्वं स्वीकृतवान्। तदनन्तरम् इस्राएल देशः अपि हिजबुल्ला संघस्य एकस्मिन् स्थाने क्षेपणास्त्र प्रहारं कृतवान्। हिंजिलिकाटु निर्वाचनक्षेत्रं रणक्षेत्रम् अभवत्। हिंजिलिकाटु क्षेत्रे विधिव्यवस्थायाः स्थितिः दिने दिने क्षीणतां गच्छति। असामाजिक क्रियाकलापानाम् उदयेन सह खलकार्यमपि वर्धमानः अस्ति। गत शनिवासरे रात्रौ हिंजिलिकाटु नगरे द्वयोः समूहयोः संघर्षे उभयतः बहवः जनाः घातिताः। द्वौ जनौ गम्भीररूपेण घातितौ च अभवताम्। एससीबी चिकित्सालये कार्यं कुर्वन्तां वैद्यानां निरीक्षणं भविष्यति। कटक एससीबी चिकित्सा केन्द्रे कार्यं कुर्वन्तः वैद्याः गृहीताः। यदि तेषां दोषः ज्ञायते तर्हि कठोर कार्यानुष्ठानं भविष्यति। नव अनुभविनां वैद्यानां दलं निर्मितम् अस्ति। अयं दलः प्रतिदिनं विभागेषु बहिर्विभागे आईसीयू इत्यत्र वैद्यानाम् उपस्थितिं द्रक्ष्यन्ति। कार्ये न सम्मिलितानाम् अनेकेषां वैद्यानां कृते कारणं दर्शयितुं सूचना अपि भविष्यति। विज्ञापनरूपेण क्षमायाचना मुद्रणं भवेत्। सर्वोच्च न्यायालयः उत्पादस्य विक्रयार्थं वृत्तपत्र विज्ञापनरूपेण क्षमायाचना मुद्रणं भवेत्। मंगलवासरे सर्वोच्च न्यायालयेन योगपुरुष बाबा रामदेवस्य पतंजलि आयुर्वेदस्य उद्योगं प्रति एतादृशः आदेशः दत्तः। सर्वोच्च न्यायालयेन उक्तं यत् क्षमायाचनं तस्मिन् एव आकारे भवेत् यथा उत्पादस्य विक्रयार्थं समाचारपत्रोपरि विज्ञापनं मुद्रितं भवति। ताइवान देशे प्रबलः भूकम्पः। तीव्रता रिक्टर मापेन 6.3 इति। ताइवान देशे प्रबलः भूकम्पः। गतरात्रौ ह्यः प्रातः यावत् ताइवान देशे प्रायः 80 भूकम्पाः अनुभूयन्ते। कालस्य सायं प्रायः 5 वादने ताइवान देशे प्रथमः भूकम्पः अनुभूतः। तदनन्तरम् अन्तरालेषु भूकम्पस्य आघातः अनुभूयन्ते स्म। तेषु केचन मृदुः आघाताः आसन्। यदा तु प्रबलतमः आघातः रिक्टर मापेन 6.3 आसीत्। इति वार्ताः। धन्यवादः। जयतु भारतम्, जयतु संस्कृतम्।